प्रातःश्रामि खलु तत्सवितु वरेण्यं रूपं हि मण्डलमृच होतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवङ्गनवि ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्। प्रातःश्रामि खलु तत्सवितु वरेण्यं रूपं हि मण्डलमृच होतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवङ्गनवि ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्। प्रातःश्रामि खलु तत्सवितु वरेण्यं रूपं हि मण्डलमृच होतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवङ्गनवि ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्। प्रातःश्रामि खलु तत्सवितु वरेण्यं रूपं हि मण्डलमृच होतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम्
प्रातर्नमामि तरणिं तनुवङ्गनवी ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालन परं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयोमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्। प्रातःश्रामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽहोतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवङ्गनवी ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालन परं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयोमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्। प्रातःश्रामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽहोतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवङ्गनवी ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालन परं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयोमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्। प्रातःश्रामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोऽहोतो तनूर्जजुंषि समानि यस्य किरणाः प्रभवादिहेतुं ब्रह्महरात्मा कमलक्ष्मं चिन्तरूपम् प्रातर्नमामि तरणिं तनुवङ्गनवी ब्रह्मेन्दुपूर्वकसुरैर्नूतमर्चितं च वृष्टिप्रमोचन विनिग्रहो हेतुभूतं त्रैलोक्यपालन परं त्रिगुणात्मकं च
प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयोरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठवन्दन विमोचनमादिदेवं श्लोकोत्रयमिदं भानुः प्रातः काले पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखं वाप्नुयात् इति श्रीसूर्य प्रातःशरणं समाप्तम्।